दशकं 41 पूतनादेहदाहः मोक्षाब्धिराहम्। व्रजेश्वरशौरिवचो निशम्य व्रजेश्वरशौरिवचो निशम्य समाव्रजन्नध्वनिपीतचेताः समाव्रजन्नध्वनिपीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य निष्पिष्टनिःशेषतरुं निरीक्ष्य कञ्चित् पदार्थं शरणं गतस्त्वां कञ्चित् पदार्थं शरणं गतस्त्वां व्रजेश्वरशौरिवचो निशम्य समाव्रजन्नध्वनिपीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य कञ्चित् पदार्थं शरणं गतस्त्वां निशम्य गोपी वचनातुधन्तं निशम्य गोपी वचनातुधन्तं सर्वेऽपि गोपा भयविस्मयान्ताः सर्वेऽपि गोपा भयविस्मयान्ताः त्वत्पातितं घोरपिशाचदेहं त्वत्पातितं घोरपिशाचदेहं देहुर्विधूरेत कुटारकृत्तं देहुर्विधूरेत कुटारकृत्तं निशम्य गोपी वचनातुधन्तं सर्वेऽपि गोपा भयविस्मयान्ताः त्वत्पातितं घोरपिशाचदेहं देहुर्विधूरेत कुटारकृत्तं त्वत्पीतपूतस्तनतच्छरीरात् त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरो हि धूमः समुच्चलन्नुच्चतरो हि धूमः शङ्कामदादागरवः किमेषः शङ्कामदादागरवः किमेषः किं चान्तनो गौल्गुलवोदवेति किं चान्दनो गौल्गुलवोतवेति त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्वुच्चतरो हि धूमः शङ्कामदादागरवः किमेषः मदङ्गसङ्गस्य फलं न दूरे मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामपि स्यात् क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन्वल्लभतल्लजेभ्यः इत्युल्लपन्वल्लभतल्लजेभ्यो त्वं पूतना मातनुताः सुगन्धिं त्वं पूतना मातनुताः सुगन्धिं मतङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन्वल्लभतल्लजेभ्यो त्वं पूतना मातनुताः सुगन्धिं चित्रं पिशाच्या न हतः कुमारः चित्रं पिशाच्या न हतः कुमारः चित्रं पुरैवागतिशौरिणेदं चित्रं पुरैवागतिशौरिणेदम् इति प्रशंसन् किल गोपलोको इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसे न्यमाङ्क्षीत् भवन्मुखालोकरसे न्यमाङ्क्षीत् चित्रं पिशाच्या न हतः कुमारः चित्रं पुरैवागतिशौरिणेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसे न्यमाङ्क्षीत् दिने दिने तप्रतिवृद्धलक्ष्मीः दिने दिने तप्रतिवृद्धलक्ष्मीः अक्षीणमङ्गल्यशतो व्रजोऽयम् अक्षीणमङ्गल्यशतो व्रजोऽयं भवन्निवासादैवासुदेव भवन्निवासादैवासुदेव प्रमोदसान्द्रः परितो विरेजे प्रमोदसान्द्रः परितो विरेजे दिने दिने तप्रतिवृद्धलक्ष्मीः अक्षीणमङ्गल्यशतो व्रजोऽयं भवन्निवासादैवासुदेव प्रमोदसान्द्रः परितो विरेजे
गृहेषु ते कोमलरूपहास गृहेषु ते कोमलरूपहास मितः कथासङ्कुलिताः कमन्यः मितः कथासङ्कुलिताः कमन्यो वृत्तेषु कृत्येषु भवन्निरीक्षा वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् समागताः प्रत्यहमत्यनन्दन् गृहेषु ते कोमलरूपहास मितः कथासङ्कुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन स्मितं कृतं मां प्रतिवत्सकेन एह्येहि मामित्युपसार्य पाणिं एह्येहि मामित्युपसार्य पाणिं त्वयि किं किं न कृतं वधूभिः त्वयि किं किं न कृतं वधूभिः अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन एह्येहि मामित्युपसार्य पाणिं त्वयि किं किं न कृतं वधूभिः भवत्वपुस्पर्शनकौतुकेन भवत्वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला नीतस्त्वमाताम्रसरोजमाला व्यालम्बिलोलम्बतुलामलासीः व्यालम्बिलोलम्बतुलामलासीः भवत्वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालम्बिलोलम्बतुलामलासीः निपाययन्ति स्तनमङ्कगं त्वां निपाययन्ति स्तनमङ्कगं त्वां विलोकयन्ति वदनं हसन्ति विलोकयन्ति वदनं हसन्ति दशां यशोदा कतमां न भेजे दशां यशोदा कतमां न भेजे शतादृशः पाहि हरे गतान् मां शतादृशः पाहि हरे गतान् मां निपाययन्ति स्तनमङ्कगं त्वां विलोकयन्ति वदनं हसन्ति दशां यशोदा कतमां न भेजे शतादृशः पाहि हरे गतान् मां श्रीहरये नमः।